श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यादिशं विवशमशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। सर्वे शब्दाः कार्यपराः इति मीमांसकानां पूर्वपक्षमादृत्य योऽयं विचारः प्रस्तुतः तद्भागं श्रीमद्वेदार्थसंग्रहे इदानीम् आलोकयामः। सर्वोऽपि शब्दः कार्यपरकः इत्येवं रूपेण पूर्वपक्षिणां मीमांसकानाम् अभिप्रायः। सिद्धपरकत्वं न भवति इति च आ गए हैं। सिद्धवस्तुपरकत्वं तु सर्वथा न भवति इति च उपपादयन्ति। मीमांसकानाम् एतत् पूर्वपक्षम् अत्र उपपाद्य सिद्धान्तोक्तरीत्या सिद्धवस्तुपरकत्वं कथं भवति इति च समुपपादयति। तदत्र पारायणं तद्ग्रन्थभागस्य यदपि कैश्चिदुक्तं सर्वस्य शब्दजातस्य विध्यर्थवादमन्त्ररूपस्य कार्याभिधायित्वेनैव प्रामाण्यं वर्णनीयम्। व्यवहारादन्यत्र शब्दस्य बोधकत्वशक्त्यवधारणासम्भवात् व्यवहारस्य च कार्यबुद्धिमूलत्वात् कार्यरूप एव शब्दार्थः। न परिनिष्पन्ने वस्तुनि शब्दः प्रमाणविति अत्रोच्यते। प्रवर्तकवाक्यव्यवहारे एव शब्दानामर्थबोधकत्वशक्त्यवधारणं कर्तव्यमिति किमियं राजाज्ञा। सिद्धवस्तुषु शब्दस्य बोधकत्वशक्तिग्रहणम् अत्यन्तसुकरम्। तथा हि केनचिद्धस्तचेष्टादिना अपवरके दण्डः स्थित इति देवदत्ताय ज्ञापयेति प्रेषितः। कश्चित्तज्ञापने प्रवृत्तोपवरके दण्डस्थित इति शब्दं प्रयुङ्क्ते। मूकवद्धस्तचेष्टामिमां जानन् पार्श्वस्थोऽन्यः प्रागव्युत्पन्नोऽपि एतस्यार्थस्य बोधनाय अपवरके दण्डस्थित इति शब्दस्य प्रयोगदर्शनात् अस्यार्थस्य अयं शब्दो बोधकः इति जानातीति किमत्र दुष्करम्। तथा बालस्तातोऽयमिति मातायं मातुलोऽयं मनुष्योऽयं मृगश्चन्द्रोऽयम् अयं च सर्पः। जय श्रीमन्नारायण। ओह
को वो ले लेंगे, रूम में ले लेंगे। ओ जय श्री नारायण। क्लास पूरा कर, रूम ले लो, चाबी ले लो। अब इसे कड़े होगी तो हाँ हाँ। जय श्री नारायण। अब आराम कीजिए, फ्रेश हो जाए। माता पितृ प्रभृतिभिः शब्दैः शनैः शनैरङ्गुलिनिर्देशेन तत्र तत्र बहुशः शिक्षितस्तैरेव शब्दैस्तेष्वर्थेषु स्वात्मनश्च बुद्ध्युत्पत्तिं दृष्ट्वा तेष्वर्थेषु तेषां शब्दानाम् अङ्गुलिनिर्देशपूर्वकः प्रयोगः सम्बन्धान्तराभावात् संकेतयिति पुरुषाज्ञानाच्च बोधकत्वनिबन्धन इति क्रमेण निश्चित्य पुनरप्यस्य शब्दस्यायमर्थ इति पूर्ववृद्धैः शिक्षितः सर्वशब्दानामर्थमवगम्य स्वयमपि सर्ववाक्यजातं प्रयुङ्क्ते एवमेव सर्वपदानां स्वार्थाभिधायित्वं संघातविशेषाणां च यथावस्थितसंसर्गविशेषवाचित्वं च जानातीति कार्यार्थे एव व्युत्पत्तिरित्यादि निर्बन्धो निर्निबन्धनः। अतः परिनिष्पन्ने वस्तुनि शब्दस्य बोधकत्वशक्त्यवधारणात् सर्वाणि वेदान्तवाक्यानि सकलजगत्कारणं सर्वकल्याणगुणाकरम् उक्तलक्षणं ब्रह्म बोधयन्त्येव। यदपि कैश्चिदुक्तं कैश्चित् शब्देन अत्र मीमांसकानां ग्रहणं। मीमांसकाः सर्वं कार्यपरकम् इत्येवं रूपेण उपपादयन्ति। तदर्थं लौकिकोऽपि दृष्टान्तः वर्तते। विधि अर्थवादः मन्त्रः एतादृश वाक्यानि यानि वर्तन्ते तानि कार्यान्विताः एव प्रामाण्यम् उपवर्णयन्ति। कार्ये अन्वयो नास्ति चेत् एतेषां वाक्यानां प्रामाण्यं न भवितुमर्हति। अत एव वैयाकरणाः अपि सर्वं वाक्यम् अस्ति भवत्यन्यतरम् इत्येवं रूपेण उपपादयन्ति। किमपि एकमपि वाक्यं क्रियापदेन विना भवितुमेव नार्हति। क्रियापदं कदाचित् तत्र न वर्तते, तथापि अस्ति भवति इत्यादि सत्तावाचकक्रियापदानाम् अन्वयः भवत्येव। सत्ता सत्त्वं स्थितिः तदपि एकं क्रियाविशेषरूपमेव इत्येवं रूपेण उपपादयन्ति। अतः सर्वं वाक्यं क्रियापरकम्। विशेषतः मीमांसकानां वाक्यानि चेत् पूर्वकाण्डोक्तानि वेदवाक्यानि तानि सर्वाण्यपि वाक्यानि विधिरूपाणि मन्त्ररूपाणि अर्थवादरूपाणि वा भवन्ति। यज्ञयागादि अनुष्ठानमेव उपपादयन्ति। विधिः आगता चेत् विधिवाक्यं यज्ञयागादि क्रियाकलापमेव विधत्ते। अर्थवादवाक्यं तद्यज्ञयागादीनां देवतादीनां च अन्येषां द्रव्याणां च स्तुतिपरकत्वेन रूपेण स्तुतिरूपे कार्ये एव अन्वयं प्राप्नुवन्ति।
मंत्रोपि तस्मिन् कार्ये अयं मंत्रः एतन्मन्त्र पुरस्चरण पुरस्सरं तत्र आहुतिः प्रदेया इत्येवं रूपेण आहुति प्रदान रूप कार्ये एव तस्य मंत्रस्यापि अन्वयः। अतः कोऽपि मंत्रः क्रियान्वयं विना भवितुमेव नार्हति। किमपि विधिवाक्यं क्रियान्वयेन विना भवितुं नार्हति। अतः एकैकस्यापि शब्दस्य कार्यान्वयेन एव प्रामाण्यम्। कार्यान्वयो नास्ति चेत् तद्वाक्यस्य कदापि प्रामाण्यमेव नास्ति। नाम अन्वयमेव न करोति इत्यर्थः। कार्ये अन्वयं प्राप्य एव तच्छब्दं स्व अर्थम् उपपादयति। द्रव्यवाचीन्यपि सर्वाण्यपि शब्दानि तदर्थम् एकेन कार्येण सह अन्वयं प्राप्यैव बोधम् उपपादयति, बोधं कारयति। अश्वः गच्छति इत्याकारक गमनक्रियान्वयेन एव अश्वशब्दस्य प्रामाण्यम्। यानमपि एवमेव। अतः सर्वोऽपि लौकिकः अपि व्यवहारः क्रियान्वयेन एव स्वस्य अर्थबोधने प्रमाणं भवति। अतः कार्याभिधायित्वेनैव प्रामाण्यं वर्णनीयम् इति च एतेषाम् अभिप्रायः। विना कार्यान्वयः तस्य वाक्यस्य प्रामाण्यमेव भवितुं नार्हति इति च उपपादयन्ति। लोके व्यवहारमपि एवमेव पश्यामः वयम्। गुरुः शिष्यं वदति अश्वम् आनय इति। पुरस्ताद् विद्यमानः शृणोति, सः आनयति। गां बधाना इति वक्ति। अश्वस्थाने गोशब्दः बधाना इत्येवं रूपेण क्रियावाक्यं तत्र क्रियाति बन्धनं, बन्धनरूपक्रियायाम् अन्वयः तस्य अश्वस्य गोः। अनन्तरम् अन्यं कमपि उक्त्वा तत्र बधाना इति प्रयोगो आगच्छति चेत् तदानीं बधाना इति पदं बन्धनरूपक्रियां वदति। अत्र अश्वो नास्ति, उष्ट्रः वर्तते इति पदार्थान्तरेण सह तस्य अन्वयं प्राप्नोति। एवं सर्वत्रापि ज्येष्ठानां योऽयं व्यवहारः भवति शब्दप्रयोगादीन कार्यादि व्यवहारः तदाधारेणैव एषः व्युत्पन्नः भवति। अस्य शब्दस्य अयमर्थः इत्येवं रूपेण निर्धारणं करोति। सर्वत्रापि कार्यान्वयं कृत्वैव तस्य पदस्य अयमर्थः इत्येवं रूपेण निर्णयमपि करोति, निर्धारणमपि करोति। विना कार्यान्वयः अर्थनिर्धारणं सर्वथा शक्यमपि न भवति। अतः व्यवहारादन्यत्र शब्दस्य शक्त्यवधारण असंभवात्। विना व्यवहारः, क्रियाव्यवहारः, कार्यव्यवहारः शब्दस्य बोधकत्वम् इदम् इत्थम् इति अवधारयितुं न शक्यते। अतः व्यवहारस्य कार्यबुद्धिमूलत्वात् व्यावहारिकानां च सर्वेषां शब्दानां कार्यान्वयत्वं निश्चीयते।
विना व्यवहारः शब्दप्रयोगः एव नास्ति। अतएव शब्दव्यवहारः इत्युच्यते। व्यवहारः इति चेदेव शब्दव्यवहारः। शब्दव्यवहारः किमधीनः? व्यवहाराधीनः। व्यवहाराधीनः नाम क्रियाधीनः। विना क्रियादिकं क्रियासम्बन्धः कोऽपि शब्दप्रयोगः भवितुमेव नार्हति। अतः व्यवहारादन्यत्र शब्दस्य बोधकत्वशक्त्यवधारण अभावात्। शब्दस्य बोधकत्वं बोधनशक्तिः व्यवहारादन्यत्र कथमपि न भवति। अतः परिनिष्पन्ने वस्तुनि शब्दः न प्रमाणम्। ब्रह्म तु सिद्धं ब्रह्म, परमपुरुषः, परं ब्रह्म, तत्र कार्यं नास्ति। परं ब्रह्म कदापि साध्यं न भवति, सिद्धं तत्। यज्ञयागादिकं साध्यं, क्रियाकलापादिना साध्यं, स्वर्गादिकं साध्यं, अग्निहोत्रादि क्रियाकलापादिना साध्यं। क्रियाकलापादिकं कार्येण विना न भवति। इत्थं क्रमेण अग्निहोत्रादि यागं करोति चेत् तद् यागफलरूपेण स्वर्गरूपं फलमश्नुते। अतः स्वर्गादिकं क्रियया साध्यं। परं ब्रह्म मया साध्यं नास्ति, तत् सिद्धमेव सर्वत्र वर्तते एव। सर्वव्यापकत्वेन रूपेण सर्वत्र अहम् इच्छामि उत नेच्छामि तथापि तत्तु वर्तते एव। सिद्धं ब्रह्म क्रियाकलापेन साध्यं नास्ति। अहं क्रियाकलापादिकं करोमि चेदपि सः यदि नेच्छति तर्हि सः स्वां न प्रकाशयति, साक्षात्कारं कर्तुं नार्हति। अतः मोक्षः सिद्धः, साध्यो नास्ति। साध्यः नास्ति, क्रियाकलापो नास्ति, तर्हि वेदान्तवाक्यानि सिद्धब्रह्मपरकाणि इति खलु उच्यते। तर्हि सिद्धस्य बोधकत्वमेव शब्दस्य न भवति। साध्ये एव शब्दस्य बोधकत्वम्। अतः कार्ये एव शब्दस्य बोधकत्वं, कार्यान्वयः एव नास्ति इति कृत्वा वेदान्तवाक्यानि सिद्धब्रह्मपरकाणि इत्येवं रूपेण उच्यते चेत् प्रमाणान्येव न भवन्ति। अतः कार्ये अन्वयः सर्वथा वाच्यः एव, अन्यथा वेदान्तवाक्यानि प्रमाणानि न भवन्ति इति तेषाम् अभिप्रायः। ते किं वदन्ति? पूर्ववेदः एव प्रमाणम्, उत्तरवेदः प्रमाणं नास्ति। कुतः? यस्मिन् कस्मिन्नपि कार्ये तस्य अन्वयो नास्ति। ब्रह्म तु साध्यं नास्ति, सिद्धं। यदि साध्यं तदानीमेव तद्वाक्यं प्रमाणं भवति। अस्माकं तु क्रियाकलापादिकं वर्तते, यज्ञयागादिकमस्ति, अनुष्ठानादिकं वर्तते। अतः पूर्वकाण्डोक्तमेव वाक्यं वेदवाक्यं प्रमाणरूपं भवति। उत्तरकाण्डोक्तं वाक्यं निखिलमपि न प्रमाणम् इत्येवं रूपेण तेषाम् अभिप्रायः। अतः परिनिष्पन्ने वस्तुनि शब्दः न प्रमाणं, साध्ये वस्तुनि एव शब्दः प्रमाणं भवति।
इत्येवं रूपेण मीमांसकानां प्रबले पूर्वपक्षे प्राप्ते उच्यते अत्रोच्यते। साध्ये वाक्यस्य प्रामाण्यं नास्ति इति तु वयं न वदामः। साध्ये एव शब्दः प्रमाणम् इति तु न भवेत्। सिद्धेपि वाक्यं प्रमाणं भवति। लोकव्यवहारः अपि सर्वत्र सिद्धे एव भवति इत्येवं रूपेण वयं भ्रमात् चिन्तयामः। किञ्चिदिव अवतीर्य लौकिकव्यवहारादिकमपि आलोकयामः तर्हि सिद्धवाक्यान्यपि प्रमाणभूतानि अर्थबोधकानि च भवन्ति। तदर्थम् अत्र उदाहरणद्वयं दर्शयति। पश्यन्तु, प्रवर्तकवाक्यव्यवहारे एव शब्दानाम् अर्थबोधकत्वशक्त्यवधारणम् इति किं राजाज्ञा? वाक्यम् इत्याकारकं प्रवर्तकं भवति चेदेव तमेव अर्थं बोधयति। अतः तद्गतमेव वाक्यं प्रमाणं, तद्गतमेव शब्दं पदं, तद्गत एव शब्दः प्रमाणम् इत्येवं रूपेण वक्तुं किम् इयं राजाज्ञा? राज्ञः आज्ञा भवति चेत् सा अनुल्लङ्घनीया भवति। एवं भवद्भिः मीमांसकैः उक्तं चेत् किं भवन्तः मीमांसकाः राजानः भवतां वाक्यं कथमपि वयम् उल्लङ्घयितुं न शक्नुमः इति वक्तुम्? अद्यतने काले तु राज्ञः वाक्यमपि उल्लङ्घयन्ति। शब्दः अर्थं बोधयति। शब्दः अर्थबोधनावसरे तत् कार्येऽन्वयं प्राप्तं वा न वा इति विचारं न करोति। तेन अन्वयो भवति चेदेव बोधो भवति इत्यपि न। केवलं क्रियावाचकं शब्दं वदतु तेनापि बोधो भवति। केवलं नामपदप्रयोगं करोतु तेनापि बोधो भवति। कार्ये अन्वयो अस्ति चेदेव तस्य बोधनम् इति तु नियमः एव नास्ति खलु। केवलं रामः इति शब्दोच्चारणेपि बोधो भवति। रामेण, रामात्, रामस्य इत्यादि भिन्न भिन्न विभक्त्यन्त शब्दानां श्रवणेन किम् अस्मत्कृते तत्तादृशस्य बोधः न भवति। भवत्येव। क्रियायाम् अन्वयो भवतु उत न भवतु, तथापि सः शब्दः स्वार्थबोधने समर्थमेव भवति। विभक्त्यन्तं चेत् विभक्त्यन्तं पदं यद्वर्तते प्रत्ययरूपं तदपि अर्थं बोधयति। तस्य पदस्यापि अन्येन क्रियापदेन अन्वयो भूत्वैव बोधः इति तु न। विभक्तिः, विभक्त्यर्थः स च अर्थः अनन्तरं क्रियायाम् अन्वयं प्राप्नोति। अथवा क्रियापदोत्तरवर्ती तिङन्तप्रत्यये कदाचित् लकारार्थे एवम् अन्यत्र अन्वयं प्राप्नोति। आकाङ्क्षानुगुणम्, उपपादयितुः तात्पर्यानुगुणम्। बोध अनन्तरमेव खलु तत् अन्वयं प्राप्नोति, बोधात् पूर्वं तु न।
अतः सर्वोऽपि शब्दः स्वार्थबोधने समर्थः एव। कोशस्य अमरकोशस्य एवं अन्यान्यकोशस्य पारायणं कुर्मः, पाठं कुर्मः, तदानीं पर्यायपदानां च सर्वेषां तेषाम् अर्थबोधः अस्मत्कृते भवत्येव। तत्र सर्वत्रापि क्रियान्वयः भूत्वा एव क्रियान्वयप्राप्त्यनन्तरमेव बोधः इति तु न नियमः। अतः सिद्धान्तिनः वयं तान् पृच्छामः, क्रियायामन्वयं भूत्वा एव तत् स्वार्थं बोधयति, एवमेव पदानां शक्तिः इति किम् इयं राजाज्ञा? एवमेव भवितव्यमिति तु आज्ञा नास्ति। आम्, भवद्भिः प्रयुज्यमानानि विधिवाक्यानि, मन्त्रवाक्यानि एवञ्च अर्थवादरूपाणि वाक्यानि, तानि सर्वाण्यपि वाक्यानि क्रियायामन्वयं प्राप्नुवन्ति यज्ञयागाद्यनुष्ठानादिक्रियासु। अतः क्रियान्वयं प्राप्य अर्थं बोधयति। क्रियान्वयं विनापि बोधयितुं सामर्थ्यं तस्मिन् अस्ति चेत् तेनैव शक्त्या अवधारणम् इति नियमनम् इति नियन्त्रणं न योग्यम्। भवन्तः नियन्त्रणं कुर्वन्ति इति कृत्वा शब्दः एवं रूपेण अर्थबोधने नियन्त्रितो न भवत्येव। माता अङ्गुल्या निर्दिश्य रात्रौ आकाशे चन्द्रमसं दर्शयति। इयं हि चन्द्रमाः इति। किं चन्द्रमसः बोधो तद् बालस्य कृते न भवति? चन्द्रमस शब्दस्य कुत्रापि क्रियायाम् अन्वयं प्राप्यैव बोधः इति तु नास्ति। क्रियापदप्रयोग अभावे स शिशुविशेषः तमर्थं न अवजानात्यपि। शब्दप्रयोगः एव भवेदित्यपि नियमो नास्ति। अङ्गचलनादिक्रियया अपि बोधो भवति, सः जानाति अपि। बहिः कोऽपि प्राणिविशेषः आगतः, तस्य तर्जनं कर्तव्यं, सङ्केतं करोति अत्र अन्तः दण्डो वर्तते तं नय इति। दण्डो वर्तते इति सङ्केतः कृतः, सः तद् उन्नीय स्वीकृत्य तत् तर्जयित्वा दूरं प्रेषयति। परन्तु पुरस्ताद् विद्यमानः कश्चन बालः विनैव शब्दप्रयोगम् अयं सङ्केतविशेषः प्रकोष्ठे दण्डो वर्तते इत्याकारक अर्थस्य बोधकः इति तु तद्बोधं जानात्येव। दण्डो वर्तते इति कथनात् प्राक् सङ्केतेन दण्डः एतत् सङ्केतेन बोधितो भवति इत्यपि अवजानाति। शब्दप्रयोगः एव एवं रूपेण अपेक्षितः इत्येव नास्ति। तर्हि तत्तादृश अवसरे शब्दः क्रिययान्वयं प्राप्यैव बोधनं करोति। एवमेव शब्दानां शक्तिः इति कथम्? घटशब्दः कम्बुग्रीवादिमद्व्यक्तिबोधने समर्थः। घटशब्दः कार्यान्वितकम्बुग्रीवादिमद्व्यक्तिबोधने समर्थः इत्येवं रूपेण किमर्थम्? घटं नया इत्येवं रूपेण यदा शब्दप्रयोगो भवति तदानीं नयेति क्रियापदस्यापि तत्र प्रयुक्तत्वात् क्रिया अन्वयेन सह तत्र घटशब्दः कम्बुग्रीवादिमद्व्यक्तिरूपम् अर्थं बोधयति।
अग्रे नया इति विद्यमानत्वात् यदि नया इति वा आनया इति वा अस्ति इति वा पतति इति वा किमपि शब्दप्रयोगः एव नास्ति, घटः इति शब्दप्रयोगः कृतः, तस्य शब्दस्य श्रवणम् अस्मत्कृते अभूत्, तेन अस्मत्कृते बोधो न भवति। कः बोधो भवति? कम्बुग्रीवादिमद्व्यक्तिः इत्याकारकबोधो भवति। तदस्ति आनया नया इत्यादि कस्यापि क्रियापदस्य अभावात् क्रियया सह अन्वयं भूत्वैव तस्य कम्बुग्रीवादिमद्व्यक्तिविशेषस्य बोधः इति नियमयितुं न शक्नुमः। कृतेऽपि नियमने कस्यां क्रियायाम् अन्वयः इत्यपि न भवति। नया इत्यर्थेऽपि सः घटमिति उक्तवान् स्यात्, आनया इत्यर्थेऽपि आनयन क्रियां मनसि निधायापि घटम् इत्येवं रूपेण शब्दप्रयोगः तेन कृतः स्यात्। घटः पतितः इत्याकारक अर्थे, घटं पातयति इत्याकारक अर्थेऽपि पातनम् इत्याकारक क्रियां मनसि निधायापि सः घटम् इत्येवं रूपेण शब्दप्रयोगं कृतवान् स्यात्। इयमेव क्रिया इत्यपि निश्चितो न भवति। क्रियान्वयं भूत्वैव अर्थं बोधयेत् इति नियमयितुं न शक्यते। अतः कार्यान्वये बोधो न भवति इति तस्य निषेधं न वदामः। सिद्धेऽपि शब्दः अर्थं बोधयति इत्येव वयं साधयामः। तेन सिद्धब्रह्मपरकं वेदान्तवाक्यादिकं च निखिलमपि अयमात्मा ब्रह्म आनंदो ब्रह्म तत्र कुत्रापि क्रियायाम् अन्वयो नास्ति। उपासीता इत्याकारक क्रिया अस्ति, ब्रह्मोपासीता इत्यादि आयाति, तत्र तु भवत्येव क्रियायाम् अन्वयः। यत्र केवलं ब्रह्मबोधकवाक्यं भवति, ब्रह्मस्वरूप उपपादकं वाक्यं सत्यं ज्ञानमनन्तं ब्रह्म, तत्र क्रियापदं नास्ति, क्रियान्वयो नास्ति, तथापि सत्यादिगुणगणविशिष्टं तत् सर्वमङ्गलविग्रहं ब्रह्म इत्येवं रूपेण तदीयं स्वरूपं एषः उपासकः अवगच्छत्येव। अतः सत्यं ज्ञानम् अनन्तं ब्रह्म इत्याकारकं वाक्यम् अर्थं बोधयत्येव। अर्थबोधने समर्थमेव, अर्थबोधने असमर्थम् इति वक्तुं न शक्यते। अतः स्पष्टयन्ति। तथा हि एकः दृष्टान्तः, केनचित् हस्तचेष्टादिना अपवरके दण्डस्थितः, अपवरकः इत्येतत् प्रकोष्ठः, दण्डः स्थितः इति प्रयोगं करोति, शब्दं प्रयुङ्क्ते मूकवद् हस्तचेष्टादिना चेष्टामिमां जानन्। अपवरके दण्डस्थितः इति देवदत्ताय ज्ञापय इति प्रेषितः। दण्डः अत्र वर्तते इति केवलं सङ्केतं करोति, तं ज्ञापय इति। सः गच्छति, तं ज्ञापयति, सः आगत्य दण्डं स्वीकृत्य गच्छति, तत् स्वकीयं कार्यं निर्वहति। दण्डः स्थितः इति शब्दप्रयोगोऽपि न कृतः, सङ्केतः कृतः। मूकवद् हस्तचेष्टामिमां जानन् पार्श्वस्थः, हस्तचेष्टां जानन् सोऽपि
एतादृश संकेतः एतादृश अर्थबोधकः इति जानाति। अव्युत्पन्नः यद्यपि दण्डशब्दमपि न जानाति, अपवर्गशब्दमपि न जानाति, शब्दप्रयोगः एव नाभूत्, तथापि तादृशमर्थं जानाति। अन्यसमये तादृशशब्दव्यवहारो भवति चेत् एषः शब्दः एतादृश अर्थबोधकः इत्यपि अवजानाति। एतस्य अर्थस्य बोधनाय अपवर्गे दण्डः स्थितः इति शब्दस्य प्रयोगदर्शनात् अस्य अर्थस्य अयं बोधकः, एतादृश अर्थस्य बोधकः शब्दः अयम् इत्यपि संकेताधारेणापि अग्रिमव्यवहारमालोक्य निश्चयं करोति। शब्दस्यापि अनुमानं करोति एषः। तत्र दुष्करं किमस्ति? अतः शब्दः अर्थं बोधयति इत्येव वक्तव्यं। शब्दः कार्यान्वितमेव अर्थं बोधयति। कार्यान्वितं न भवति इति न, कार्यान्वितमेव इति अवधारणं क्रियते खलु, तत्रैव अस्माकं विरोधः। अपरमेकं दृष्टान्तं तदेव उक्तं खलु, माता इयं चन्द्रमाः इत्यादिरूपेण दर्शयति। बालः तातोऽयमिति, अयं तातः इत्येवं रूपेण परिचाययति माता, अयं मातुलः इति परिचाययति, इयं जामाता इति वक्ति। किं तत्कृते बोधो न भवति? अयं तातः, अयं माता, अयं मातुलः, अयं मनुष्यः, अयं मृगः, अयं हि चन्द्रः, अयं सर्पः इति मातापितृप्रभृतिभिः शब्दैः शनैः अङ्गुलिनिर्देशेन, माता तु अङ्गुलिनिर्देशपुरस्सरमेव खलु पाठयति, बोधयति। तत्र बहुशः शिक्षितः अयं शब्दः तदर्थबोधकः, अयं शब्दः तदर्थबोधकः इति जानाति। तत्र क्रियायामन्वयः भवेदेव इति किं नियमः? मातुलोऽयं गच्छति इति वदति चेदपि बोधो भवति, गमनक्रियान्वयेन सह मातुलस्य बोधः। क्रियापदं विना अयं मातुलः इत्येवं रूपेण शब्दप्रयोगो भवति चेदपि अङ्गुलिनिर्देशेन अयं शब्दः एतादृशस्य मनुष्यस्य, मनुष्यविशेषस्य बोधकः इति सः जानात्येव। अतः शब्दः, मातुलशब्दः मातुलरूपपदार्थ मनुष्यविशेषबोधकः भवत्येव। कस्यामपि क्रियायां तत्र अन्वयो नास्ति। तैरेव शब्दैः तेष्वर्थेषु स्वात्मनः बुद्ध्युत्पत्तिं दृष्ट्वा, तैः शब्दैः तेषु अर्थेषु, मातुलार्थे, पितृर्थे, पितृरूपार्थे, मातृरूपार्थे, चन्द्ररूपार्थे अर्थबोधनं जानाति सः। तेष्वर्थेषु तेषां शब्दानाम् अङ्गुलिर्देशपूर्वकः प्रयोगः सम्बन्धान्तराभावात् संकेतयितु पुरुष अज्ञानाच्च बोधकत्वनिबन्धन इति क्रमेण निश्चित्य पुनरप्यस्य शब्दस्य अयमर्थः इति बुद्धिपूर्ववृद्धैः शिक्षितः सर्वशब्दानाम् अर्थम् अवगम्य स्वयमपि सर्ववाक्यजातं प्रयुङ्क्ते। अंगुलिनिर्देशपूर्वकः प्रयोगः मातापितॄणां गुरूणां च
तत्र अन्यः कोऽपि सम्बन्धः नास्ति, केवलं शब्दप्रयोगः, अर्थेन सह अन्वयः। संकेतं करोति, एवञ्च यः जानाति सः तत् अवगत्य अग्रे सरति। गुरुकुलादिषु गुरोः व्यवहारादिकम् आलोक्यैव, गुरोः शब्दप्रयोगादिकम् आलोक्यैव एते शब्दाः एतदर्थबोधकाः इत्येवं रूपेण एते जानन्ति। व्यवहारेण तु भवत्येव, क्रियान्वयो अस्ति चेत् क्रियान्वयेन जानाति, क्रियान्वयो नास्ति चेत् केवलं शब्दप्रयोगेनापि तत्तदर्थबोधनं श्रोतॄणां कृते भवत्येव। संकेत इति पुरुष अज्ञानाच्च बोधकत्वनिबन्धनः इति क्रमेण निश्चित्य अयं शब्दः एतदर्थबोधकः, तत्र शब्दप्रयोगकर्तापि अपेक्षितः इति नास्ति। स च शब्दः स्व अर्थबोधने अन्यां क्रियाम् अवलम्बते कामपि इत्यपि वक्तुं न शक्यते। अतः सर्वेषामपि शब्दानां प्रयोग आधारेण एषः अवगच्छत्येव। अतः सर्वेषां शब्दानां क्रियायामन्वयः भवेदेव इति अवधारणं योग्यं नास्ति। ततश्च सोऽपि सर्ववाक्यजातं प्रयुङ्क्ते स्वयमपि एवं रूपेण प्रयोगं करोति अवगत्य। एवमेव सर्वपदानां स्व अर्थाभिधायित्वं संघातविशेषाणां च यथावस्थितसंसर्गविशेषावस्थितं च जानाति इति कार्यार्थे एव व्युत्पत्तिः इत्यादि निर्बन्धः निर्निबन्धनः। कार्यार्थे एव शब्दानाम् अर्थवत्वम् इति योऽयं निबन्धनं क्रियते तत्र किमपि निबन्धनमेव नास्ति। निर्निबन्धनः, निर्गतः बन्धनविशेषः यस्मात् सः निर्निबन्धनः। एतस्मिन् नियमे नियम एव नास्ति। नियमो अस्ति चेत् सः नियमितः इति वक्तुं शक्यते। निर्नियमितः। अतः परिनिष्पन्ने वस्तुनि शब्दस्य बोधकत्वशक्त्यवधारणात् परिनिष्पन्नेऽपि शब्दे अर्थस्य बोधनशक्त्यवधारणम् इदम् इत्थमेव एतादृशमेव अर्थं बोधयति इति अवधारणं कर्तुं शक्यते। कार्ये एव अन्वयः भवेत् इति न नियमः। अतः वेदान्तवाक्यानि सकलजगत्कारणं सर्वकल्याणगुणाकरं परमपुरुषं भगवन्तं सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानि निखिलानि बोधयन्त्येव। तेषां क्रियापदरहितानां विधिवाक्याद्यन्वयरहितानां वाक्यानां विधि अर्थवाद मंत्र इत्यादि अन्वयरहितानां वाक्यानां बोधो न भवत्येव इति वक्तुं न शक्यते। अतः सर्वकल्याणगुणाकरम् उक्तलक्षणं ब्रह्म सत्यं ज्ञानमनन्तं ब्रह्म इत्यादीनि च वाक्यानि बोधयन्त्येव। कार्यार्थे एव
शब्दानां बोधकत्वम् इति अवधारणं न योग्यम् इति सिद्धान्तिनाम् अभिप्रायम् उक्त उदाहरणद्वयेन उपपादनमकरोत्। तदग्रेपि आग्रहं कुर्वन्ति चेत् कार्ये एव अन्वयः अन्यथा न भवति इति। यथा भवन्तः अक्रियं वाक्यं सर्वम् अस्ति भवत्यन्यतरम् इत्येवं रूपेण वदन्ति, तदानीं तथा वयमपि अत्र सर्वत्रापि यद्वाक्यं भवति सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि सर्वाणि वाक्यान्यपि उपासनरूपक्रियान्वयं प्राप्नुवन्त्येव। तमुपास्व सत्यं ज्ञानमनन्तं ब्रह्म तमुपास्व आनंदो ब्रह्म तमुपास्व इति उपासनक्रियायाम् अन्वयो भवत्येव। यदि आग्रहं कुर्वन्ति तर्हि एवं तु आग्रहं कर्तुं न शक्नुवन्ति। विनैव क्रियापदादिकं लोके व्यवहारः दृष्टः, तेषां शब्दानां बोधोऽपि भवति। अम्बा तातुल मातुलादीन् निर्दिश्य माता वक्ति खलु। अतः यथा कथमपि तद्विरोधं कर्तुं न शक्नुवन्ति, तथापि भवत्कृते आग्रहश्चेत् उपासनरूपक्रियायाम् अन्वयो अस्त्येव वेदान्तवाक्यानामिति। वाक्यानामपि उपासनरूपक्रियान्वयः कथमपि विरुद्धम् इति उपपादयितुं न शक्यते। क्रियायामन्वयोऽपि वर्तते एव। तत् कथमिति चेत् तुष्यतु दुर्जनन्यायः। यद्यपि भवान् दुर्जनः, तथापि भवत्कृते तु सन्तोषः भवेत् खलु। दुर्जनः सन्तुष्टः चेत् कार्यं शीघ्रं भवति। सज्जनः अतिसन्तुष्टस्तु कदापि न भवत्येव। दुर्जनः शीघ्रं सन्तुष्टः भवति चेत् कार्यं भवति। अतः ये परं कार्यान्वयमिति उपपादयन्ति, तेषां दृष्ट्या तु अत्रापि एकं कार्यम् उपासनरूपकार्यं, तादृश उपासनरूपकार्यान्वयः सर्वेषां वाक्यानां वर्तते एव। अतः वेदान्तवाक्यान्यपि निखिलानि उपासनरूपक्रियायाम् अन्वयं प्राप्नुवन्त्येव इत्याकारकम् एकं समाधानं तु अस्ति एव। अतः अग्रे अपि च कार्यार्थे एव व्युत्पत्तिरस्तु इत्यादि। तत्कथमिति अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः।